ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। यथा पूर्वमुक्तमासीत् अत्र केचन श्लोकाः बहु प्रसिद्धाः सन्ति वेदान्तशास्त्रे। अतः कंठस्थीकरणाय प्रयत्नः करणीयः। यथा प्रथमश्लोकः एव तथा अस्ति, केनापि प्रयत्नः कृतः अस्ति तर्हि श्रावयतु एकवारम्। श्रावयतु। रूपं दृश्यं लोचनं दृक् तद्दृश्यं दृक्तुमानसं दृश्याद्वितयः साक्षी दृगेव न तु दृश्यते। इतोपि कस्यापि कंठस्थमस्ति? अहं यदा पठन् आसम् तदा गुरवः यदा अस्माकं महामण्डलेश्वराः एवं पृच्छन्ति स्म तदा पूर्वं कंठस्थीकृतं न भवति स्म, परन्तु तस्मिन् समये एव दृष्ट्वा किञ्चित् निमेषाभ्यन्तरे अहं श्रावयामि स्म। तदा ते हसित्वा वदन्ति स्म, केचन तु तथा सन्ति अनुक्षणमेव स्मृत्वा वदन्ति। एवमपि कर्तुं शक्यते। क्षणाभ्यन्तरे यावान् एकः वदति द्वितीयः वदति तावत्कालं स्मरणे आगच्छति एव। चत्वारि वाक्यानि एव भवन्ति खलु, चत्वारः पादाः। अस्तु, इतः परं कुर्वन्तु। बहु किमपि नास्ति। अस्माकं किमपि कार्यं कुर्वन्तः भवामः तर्हि एकस्मिन् लघुकर्गजखण्डे लिखित्वा चायपानं कुर्मः वा काफीपानं वा अथवा किमपि कार्यमस्ति, मार्गे गमनसमये अपि मनसि चिन्तयामः चेत् स्मरणं भवति, स्मरणे तिष्ठति, कंठस्थं भविष्यति।
एवं कृत्वा तदर्थं स्पेशल समयः निष्कासनीयः इति नास्ति, कुर्मः चेत् भविष्यति। अस्तु, एकवारम् उच्चारणं कुर्मः आरम्भतः। रूपं दृश्यं लोचनं दृक् रूपं दृश्यं लोचनं दृक् तद्दृश्यं दृक्तु मानसम् तद्दृश्यं दृश्याधिवृत्तयः साक्षी दृश्याधिवृत्तयसाक्षी दृगेव न तु दृश्यते नीलपीतस्थूलसूक्ष्म ह्रस्वदीर्घादिभेदतः नानाविधानि रूपाणि पश्येल्लोचनमेकधा आन्ध्यमान्द्यपटुत्वेषु नेत्रधर्मेषु चैकधा संकल्पयेन्मनस्रोत्र त्वगादौ योज्यतामिदम् कामः संकल्पसन्देहौ श्रद्धा श्रद्धे धृतितरे धीर्धीर्धीरित्येवमादीन् भासयत्येकदाचितिः एतस्मिन् प्रकरणे इदानीं त्वं पदार्थ विवेचनं प्रचलति। त्वं पदार्थ विवेचनम् इत्युक्ते जीवः, तत्पदार्थ विवेचनम् इत्युक्ते ईश्वरः चैतन्यम्। इदानीं त्वं पदार्थ विवेचनं जीवस्य विवेचनं प्रचलति। जीव विवेचने प्रथमम् अत्र जीवः द्रष्टा, सः यः द्रष्टा जीवः वास्तविकतया तस्य द्रष्टृत्वं कथमस्ति इति दर्शयति। यतः अवास्तविकतया एव द्रष्टृत्वं सर्वेषां प्रतीयते। कारणं चक्षुमधिकृत्य अर्थात इंद्रियाणि अधिकृत्य मनः अधिकृत्य मनः वा बुद्धि वा इति बुद्धिमधिकृत्य मनः अधिकृत्य वा सामान्यतः सर्वेषाम् अहम् इति बोधः भवति। अहम् एव द्रष्टा। यथा कोऽपि पृच्छति कः जानाति, अहं जानामि। कः वदति, अहं वदामि। कः एतस्य साक्षी, अहम् एतस्य साक्षी। अतः अहम् इत्येव द्रष्टा इति। परन्तु अहम् इति एतस्य वास्तविकं स्वरूपं किम्, तस्य बोधः नास्ति। इन्द्रियाणि अधिकृत्य अहम् इति बोधः अस्ति। यथा देहम् अधिकृत्य अहम् इति बोधः अस्ति। सामान्यतः कस्त्वम् इति पृष्टे सति जनाः किं वदन्ति, स्वस्य नाम वदन्ति। स्वस्य नाम वदन्ति इत्युक्ते
आत्मनः तु तदेव नाम नास्ति, यतः एतस्मात् पूर्वमपि जन्म प्राप्तमासीत्। तदानीं तस्य आत्मनः यत् यः देहः आसीत् तस्य अपरं किमपि नाम, पूर्वजन्मनि अपरं किमपि नाम, पूर्वजन्मनि अपरं किमपि नाम, पूर्वजन्मनि अपरं किमपि नाम। अतः एतस्य आत्मनः एवं बहुविध देहाः सन्ति। कस्य देहस्य नाम एतस्य नाम भवितुमर्हति, मम नाम भवितुमर्हति, भवतः वा भवत्याः वा नाम भवितुमर्हति, परं देहमधिकृत्य एव परिचयः भवति। अर्थात् कः दृष्टवान्, अहं दृष्टवान्, अहं दृष्टवान् इत्युक्ते अहम् अमुकः, अमुकं नाम, अमुक आकारः, अमुक वर्णः, अमुक प्रकारिका बुद्धिः, दृष्टिः, तेजस्वी वा मंदबुद्धिर्वा इत्यादि रीत्या एव अस्माकं सर्वेषां बोधः भवति। अतः देहमधिकृत्य, इन्द्रियाणि अधिकृत्य, मनः अधिकृत्य, बुद्धिम् अधिकृत्य अस्माकं सर्वेषाम् अहमिति प्रयोगः भवति। अतः अहमिति प्रयोगः यदा भवति तर्हि वस्तुतः अहं कः, यदि अहं साक्षी, अहं द्रष्टा चेत् वास्तविकतया कः अहम् इति एव अत्र विवेचनं प्रचलति। तथा प्रप्रथमतया इन्द्रियमधिकृत्य, यथा इदानीं देहमधिकृत्य अस्माभिः अवगन्तव्यं। यदा इन्द्रियमधिकृत्य वदति तदा देहः तु स्वयमेव बहिर्भवति। यदा लोचनम् इति द्रष्टा इति यदा उच्यते तदा एतस्मात् पूर्वं देहः अहं द्रष्टा इति देहमधिकृत्य यदा वदामि तदा देहः इति विषयः तु गच्छति एव। यदा लोचनम् इति द्रष्टा इति उच्यते तदा देहः तु एतस्य लोचनस्य विषयः अस्ति। हस्तपादादिकं सर्वम् अस्माभिः दृश्यते खलु। अतः स्वाभाविकतया सहजतया देहः दृश्यकोटौ आगच्छति। एवं चेत् देहविषये अत्र वक्तुम् आवश्यकता नास्ति। अतः लोचनम् अधिकृत्य, इन्द्रियम् अधिकृत्य अत्र प्रप्रथमतया उच्यते। परन्तु विचारेण किं दृष्टम्? द्वितीयेन श्लोकेन यथा उक्तम्, नीलादि वर्णाः सन्ति, एतस्मिन् जगति सर्वमपि यत्किमपि पश्यामः किंचन नाम अस्ति, कश्चन आकारः अस्ति, किंचन रूपमस्ति, कश्चन वर्णः अस्ति। एवं विविध वर्णेषु विविध आकारेषु किंचन एकं रूपं सर्वपदार्थानां सर्वेषामपि अस्ति। चक्षुरिन्द्रियम् एकम् एव तत्, अर्थात् एकं चक्षुः एव एतत् सर्वं स्वाभाविकतया सर्वप्रकारं यदस्ति तत् पश्यति, तस्य बोधं प्राप्नोति। अतः एकधा लोचनम् एकधा तानि सर्वाणि रूपाणि नानाविधानि पश्यति इति उक्तम्। एकधा इत्युक्ते एकधा अर्थात् एकं लोचनमेव सर्वप्रकारकं यत् ज्ञानमस्ति, यत् दृश्यमस्ति तस्य दृश्यस्य बोधः ज्ञानम् एकं लोचनम् एव प्राप्नोति। एकधा अर्थात् समानरीत्यापि सर्वेषां पदार्थानां ज्ञानम् एकमेव चक्षुः इति। एवं चक्षुषि अपि भेदाः सन्ति, धर्माः सन्ति।
चक्षुः कदाचित् सम्यक् कार्यं करोति, अवस्थां प्राप्य असम्यक् कार्यं करोति, कदाचित् किंचित् अपि कार्यं न करोति। अतः तत्र सम्यक्त्वम् असम्यक्त्वम् अथवा न किंचित् करम् इति दृष्ट्वा किम् उच्यते? पटुता, मंदता, अंधता, आंध्यं मांद्यं पटुत्वम् इति अधिकृत्य यथा चक्षुरिन्द्रियस्य इदानीं पटुत्वम् इति बोधः कस्य भवति? मनसः। चक्षुरिन्द्रियस्य अंधत्वम् बोधः मनसः। यः प्रज्ञाचक्षुः अस्ति सः पुरतः अस्ति चेत् तं पृच्छामः, सः स्वयमेव वदति अहं तु अंधः अस्मि, अहं किमपि द्रष्टुं न शक्नोमि, भवान् वर्णनं करोतु कीदृशं दृश्यमस्ति इति। अर्थात एतेन एतत् स्पष्टतया अवगम्यते। चक्षुः अपि विषयः भवति। चक्षुषः पटुत्वं, चक्षुषः मंदत्वं, चक्षुषः अंधत्वं सर्वेपि बोधविषयाः। यथा चक्षुषि एते भेदाः सन्ति तथैव सर्वेषु इन्द्रियेषु सन्ति। स्वादेन्द्रियमपि कदाचित् सम्यक् स्वादं प्राप्नोति, कदाचित् अन्यः प्रष्टव्यः भवति, पश्यतु स्वादः कथमस्ति इति। कदाचित् सम्यक् न प्राप्यते, कदाचित् न प्राप्यते इत्यपि भवति। तथैव घ्राणेन्द्रियं कदाचित् सम्यक् गन्धः बहु दूरतः अस्ति चेदपि अवगन्तुं शक्नोति, कदाचित् न अवगन्तुं शक्नोति। केचन शक्नुवन्ति, केचन न शक्नुवन्ति। अतः तत्रापि पटुत्वं मंदत्वम् एतत् सर्वमस्ति। एवं सर्वेषु इन्द्रियेषु एते धर्माः। एतेषां सर्वेषाम् इन्द्रियाणाम् एतान् धर्मान् कः पश्यति? मनः। एतत् मनः एव एकधा, एकः एव मनः एक प्रकारेण सर्वेषाम् अनुभवं प्राप्नोति। अतः तस्य वर्णनं कृतं मनः इति। मनः एकधा पश्यति। संकल्पयेत्, संकल्पयेत् इत्युक्ते संकल्पनां करोति इत्युक्ते एतदेवम् इति संकल्पयति। एवं यदा मनः इति किम्? मनः बुद्धिः चित्तम् अहंकारः इति अंतःकरणस्य धर्माः सन्ति। अतः मनसि संकल्पः विकल्पः अस्ति खलु, मनसि भयम् अस्ति खलु, बुद्धौ श्रद्धा अस्ति खलु, बुद्धौ धैर्यम् अस्ति खलु। अतः मनः बुद्धिम् अधिकृत्य यतः अंतःकरणस्य एकः एव भागः, अतः वृथादीघीकरणापेक्षया एकस्मिन् एव श्लोके मनः इति यदा उच्यते तदा बुद्धिरपि इति अवगन्तव्यं, चित्तमपि इति अवगन्तव्यम्। एते सर्वेपि अंतःकरणस्य धर्माः इति अस्माभिः अवगन्तव्याः। एते सर्वेपि धर्माः, एतेषां स्वाभाविकतया काञ्चन धर्मान् अत्र आचार्यः निर्दिशति। यथा कामः, संकल्पः, संदेहः, श्रद्धा अश्रद्धा, धृतिः अधृतिः, प्रीः धीः हीः एते सर्वेपि धर्माः अंतःकरणस्य धर्माः सन्ति, मनसः धर्माः, बुद्धेः धर्माः सन्ति। अतः एते धर्माः अपि ज्ञानस्य विषयाः भवन्ति। अहम् एतद् अवगच्छामि, अहं भयम् अनुभवामि इति भयस्य अनुभविता तत्र मनः नास्ति, अहमस्मि। यतः भयं तु मनसः धर्मः अस्ति। अहं धैर्येण वदामि, यदा अहं धैर्येण वदामि, धीरतापूर्वकं
कार्यं करोतु इत्यादि वचनानि यदा उच्यन्ते तदा धैर्यं बुद्धेः विषयः अस्ति। धैर्यं धारयतु, तत्र बुद्धेः विषयः, बुद्धिः धैर्यं धारयति। अतः बुद्धिः मनः एतेषां सर्वेषाम् एते धर्माः सन्ति, परन्तु एतान् धर्मान् बुद्धिः स्वयमेव स्वस्य धर्मम् अवगन्तुं न शक्नोति। मनः स्वयमेव स्वस्य धर्मम् अवगन्तुं न शक्नोति। यथा मनुष्यः यथा स्वयमेव स्वस्य स्कन्धे आरुह्य उपवेष्टुं शक्नोति। अहं वदामि, भवान् एकं कार्यं करोतु, भवतः स्कन्धे आरोहणं कृत्वा तत्र उपविशतु। शक्यते? न शक्यते। अतः एतैः स्वस्य धर्माणां स्वयमेव बोधः प्राप्तव्यः इति न भवति। अतः कः विषयीकरोति? तस्य द्रष्टा बुद्धः कः इति यदा चिन्त्यते तदा अवगम्यते यत् इतोपि अन्तः एकं किमपि तत्त्वमस्ति, तत् तत्त्वम् एतत् सर्वं पश्यति, अवगच्छति। तर्हि तत् तत्त्वं किं? तदेव आत्मतत्त्वमस्ति। अतः तस्य आत्मतत्त्वस्य कृते अत्र पदप्रयोगः कृतः चितिः। चितिः एकधा। एकधा अर्थात् सर्वविषयाणां यथा अस्ति तथा बोधः एका एषा चितिः एव प्राप्नोति, जानाति, अवगच्छति इति। चितिः इत्येव आत्मा अस्ति। चितिः इत्येव आत्मा। अतः कदाचित् ब्रह्म परमात्मनः विषये कदाचित् चितिः उच्यते। चितिः इति स्त्रीलिंगे। कदाचित् चित् उच्यते। चित् चित् अर्थात् चिदाभासः इति आगमिष्यति अग्रे। चिदाभासः चित् चैतन्यस्य आभासः चित् उच्यते। चित् इति नपुंसके, तदपि ब्रह्म एव। कदाचित् चैतन्यम् उच्यते, तदपि ब्रह्म एव। कदाचित् चेतनः उच्यते, तदपि ब्रह्म एव। एवं विविधरीत्या पदप्रयोगाः भवन्ति। अतः एकस्मिन् लिंगे इति ब्रह्म निर्देशः नास्ति। ब्रह्म निर्देशनं न एकस्मिन् लिंगे, यतः ब्रह्मणः किमपि लिंगं नास्ति। ब्रह्म न तु स्त्री, न पुरुषः, न नपुंसकः। अतः कस्मिन् लिंगे किमपि विशिष्य वक्तुं शक्यते? नास्ति। विशिष्य वक्तुं न शक्यते, अतः सर्वं वक्तुं शक्यते, किमपि वदतु। अतः शास्त्रेषु सर्वलिंगेषु चैतन्यस्य कृते पदप्रयोगः क्रियते। एते सर्वे पर्यायवाचिनः शब्दाः भवन्ति। अतः चितिः इत्येव आत्मा। अयमात्मा एव सर्वान् विषयीकरोति, अर्थात् अंतःकरणस्य धर्मानपि विषयीकरोति। एतदन्तःकरणं यदा मनरूपेण अस्ति, मनसः धर्मान्, बुद्धिरूपेण अस्ति अर्थात् बुद्धिवृत्तिः अस्ति, तदा बुद्धिवृत्तेः धर्मान्, चित्तमस्ति, चित्तस्य धर्मान्, अहंकारः अहंकृतिः अस्ति, तस्य धर्मान्, सर्वान् अपि धर्मान्। ततोपि ऊर्ध्वं गच्छामः चेत् इन्द्रियाणि सन्ति, इन्द्रियाणां धर्मान् अपि। अतः सर्वेषामपि धर्माणाम् अवबोधः एषः एकः चेतनः, एषा एका चितिः एव करोति इत्यर्थः। एवं चेत् आरम्भतः, आरम्भे किम् आसीत्? दृश्यं सर्वम् आसीत्। तस्य तेषां सर्वेषां दृश्याणां द्रष्टा चक्षुः आसीत्। अन्ततो गत्वा किञ्चित् विचारेण किं प्राप्तं? चक्षुरपि दृश्यमस्ति, विषयः भवति, मनसः विषयः भवति। अतः चक्षुः द्रष्टा न इति सिद्धम्। तेन मनः द्रष्टा इति अभवत्। किञ्चित् विचारेण ज्ञातं मनः अपि चैतन्यस्य चितेः विषयः भवति। अतः मनः अपि द्रष्टा न। अन्ततो गत्वा किं ज्ञातं? चितिः द्रष्टा अस्ति। एवम् इदानीं प्रश्नः भवति, तर्हि चितिः अपि तथा यथा चक्षुः
यथा मनः बुद्धिः द्रष्टा नास्ति विषयः भवति तथैव किं चितिरपि विषयः भवति कस्यचित् चिति अपि द्रष्टा न स्यात् दृश्यं स्याद् वा इति अतः तद् विषये चिन्तनं करणीयं भवति तच्चिन्तयितुमेव अग्रिमश्लोकस्य आरम्भः भवति उच्चारणं कुर्मः नोदेति नास्तमेत्येषा नोदेति नास्तमेत्येषा न वृद्धिं याति न क्षयम् न वृद्धिं याति न क्षयम् स्वयं विभात्यथान्यानि स्वयं विभात्यथान्यानि भासयेत् साधनं विना भासयेत् साधनं विना नोदेति नोदेति नास्तमेत्येषा न वृद्धिं याति न क्षयम् स्वयं विभात्यथान्यानि भासयेत् साधनं विना पदच्छेदं पश्यामः आदौ न उदेति न हस्तम एति एषा न वृद्धिं याति न क्षयम् स्वयं विभाति अथ अन्यानि भासयेत् साधनं विना अन्वयं पश्यामः एषा एषा अर्थात एषा चितिः एषा इति सर्वनाम शब्दः अस्ति सर्वनाम शब्दस्य प्रयोगः संज्ञा शब्द प्रयोग अनन्तरं भवति अर्थात अव्यवधानपूर्वकम् एव संज्ञा शब्दस्य प्रयोगः कृतः भवति तदा तदर्थं सर्वनाम शब्दस्य प्रयोगः क्रियते यथा देवदत्तः गच्छति अयं देवदत्तः गत्वा अथवा अयं गत्वा आगमिष्यति तदा देवदत्तः गच्छति इति संज्ञा शब्दः तस्य देवदत्तस्य कृते अयम् इति सर्वनाम शब्दः तथैव पूर्वं चितिः इति पदप्रयोगः अभवत् चितिः स्त्रीलिङ्गे आसीत् अतः तस्य कृते एव एषा इति सर्वनाम पदम् एषा चितिः एषा न उदेति न अस्तम एति न वृद्धिं याति न क्षयं याति याति पदस्य तत्र अध्याहारं कुर्मः अथवा न वृद्धिं न क्षयं याति एवं अन्वयं कर्तुं शक्नुमः स्वयं विभाति अर्थात विभाति इति क्रियापदमस्ति तस्य कर्ता कः इति अध्याहर्तव्यं भवति परन्तु एषा चितिः तदेव अत्र कर्तृपदरूपेण स्वीकरणीयं तत्र अन्वयः गच्छति एषा एव अतः एषा लेखनस्य आवश्यकता नास्ति केवलम् अवबोद्धुमेव स्वयं विभाति अथ अन्यानि साधनं विना साधनं भासयेत् इति अन्वयः अस्ति एषा अर्थात एषा चितिः न उदेति अर्थात उदयं न प्राप्नोति उदिता न भवति अर्थात उत्पन्ना न भवति एषा चितिः न अस्तम एति अतः अस्तम अपि न गच्छति अर्थात एतस्य न तु आदिः अस्ति न च अन्तः अस्ति एषा चितिः वृद्धिं न याति अर्थात एतस्यां किमपि वर्धनं भवति इति नास्ति
न क्षयमपि न याति, क्षयमपि न प्राप्नोति। स्वयं अर्थात स्वयमेव विभाति, विभाति अर्थात प्रकाशते। अथ तथा च अन्यानि अपि साधनं विना भासयेत, अन्य साधनं विना प्रकाशयते इति शब्दार्थः। अर्थं पश्यामः। एषा चितिः न उदेति, यथा एतावता अस्माभिः पूर्वं दृष्टम्। पूर्वं दृश्यकोटौ किं किं दृष्टम्? सर्वमपि नामरूपात्मकं जगत्। जगति नाम च रूपं च, एतद्द्वयमेव अस्ति। अतः नाम रूपात्मकं जगत्। एतत् सर्वमपि नाम रूपात्मकं यत् जगत् अस्ति, तज्जगत् यत् दृश्य रूपेण अस्ति, तत् तस्य किंचित विचारं कुर्मः चेत् उत्पद्यते। एकैकं पश्यामः चेत्, यथा समग्रां सृष्टिं स्वीकुर्मः चेत् सृष्टिः अपि उत्पद्यते। अतः सृष्टेः उत्पत्तिः अस्ति, सृष्टेः स्थितिः अस्ति। स्थिति इत्युक्ते सृष्ट्यां किमपि किमपि वर्धते, किमपि न्यूनं भवति। वयं जानीमः, पूर्वम् अस्माकं राष्ट्रे सरस्वती, माता सरस्वती इति एका नदी आसीत्। इदानीं केवलं सरस्वत्याः नाम अस्ति, नदी नास्ति, नदी रूपं समाप्तं, जलं नास्ति। अतः कदाचित् एवं प्रकारेण क्षयं प्राप्नोति। एतस्यां सृष्ट्यां पश्यामः चेत् कति नगराणि पूर्वम् आसन्, इदानीं पश्यामः चेत् कति नगराणि सन्ति। वृद्धिः, नगराणां वृद्धिः। कति ग्रामाः आसन्, इदानीं पश्यामः चेत् कति ग्रामाः सन्ति, ग्रामाणां वृद्धिः। कति पर्वताः आसन्, इदानीं पश्यामः चेत् नष्टाः केचन जनाः पर्वतं सर्वं स्वीकृत्य विक्रयणं कृतवन्तः, किमपि किमपि निर्माणं कृतवन्तः। पाषाणं स्वीकृत्य मार्बल इत्यादि विक्रयणं कृतवन्तः। मृत् स्वीकृत्य ततः मृदपात्राणि कृतवन्तः। टाइल्स सर्वं निर्माणं ततः एव मृत्तः एव क्रियते, तादृशं सर्वं स्वीकृत्य। अतः कदाचित् तु पर्वताः एव समाप्ताः। एवं सृष्ट्यामपि वृद्धिं क्षयम् एतत् पश्यामः। वृद्धिक्षयम् इत्युक्ते सृष्टिः न नष्टा, सृष्टिः उत्पन्ना, अनन्तरं सृष्टिः वर्तते, परन्तु एतस्यां सृष्ट्यां वृद्धिक्षयम् अस्ति। किमपि अधिकं किमपि न्यूनं जायमानम् अस्ति। केचन वृक्षाः नासन् सन्ति, केचन प्राणिनः आसन् न सन्ति, केचन अन्य प्राणिनः दृश्यन्ते। एवं संख्या पूर्वं न्यूना आसीत् मनुष्याणाम्, इदानीम् अधिका अस्ति। एवं वृद्धिक्षयं सृष्टौ यथा स्थूल पदार्थेषु अस्माभिः दृष्टम्, तथैव एतेषु स्थूल पदार्थेषु सूक्ष्म पदार्थतया सूक्ष्म सृष्टिरपि अस्ति। अर्थात पंचभूतानां स्थूल रूपं दृष्टम्, एतत् पंचभूतानां सूक्ष्म रूपमपि अस्ति। मनः, बुद्धिः, इन्द्रियाणि, एतत् सर्वं सूक्ष्ममेव, पंचभूतानामेव कार्यमस्ति। एतेषामपि उत्पत्तिः अस्ति, एतेषामपि स्थितिः अस्ति। एतेषामपि स्थितिः अस्ति इत्युक्ते मनः अपि कदाचित् शान्तं भवति, कदाचित् अशान्तं भवति, कदाचित् आनन्दं प्राप्नोति, कदाचित् आनन्दस्य कृते आनन्दं प्राप्तुं प्रयत्नं करोति। बुद्धिरपि कदाचित् कार्यं करोति, कदाचित् न करोति,
कदाचित् आनंदं प्राप्नोति, आनंदेन तिष्ठति, कदाचित् न प्राप्नोति। एवं मनः बुद्धिः देहः अपि अस्माकं देहः, अस्माकं देहं पश्यामः, एतस्य देहस्य जन्म अस्ति, जन्म अस्ति, जन्म अनन्तरं स्थितिः, स्थित्यां किमस्ति, आरंभे बालदेहः, अनन्तरं किशोरावस्था, बाल्यावस्था, पश्चात् किशोरावस्था, पश्चात् युवावस्था, पश्चात् वृद्धावस्था। अतः सर्वासु अवस्थासु वयं पश्यामः वृद्धिः वृद्धिः वृद्धिः, अनन्तरं क्षयं क्षयं क्षयम्, अतः क्षीयते। एवं यत् किमपि उत्पद्यते तत्सर्वं तिष्ठति अपि। हाँ, कालः तस्य पदार्थस्य आधारेण भवितुं शक्नोति, अर्हति, अर्थात् कियन्तं कालं तिष्ठति इति। परन्तु स्थितिः एवं चेत् उत्पत्तिः स्थितिः, अनन्तरम् अन्ततो गत्वा लयः समाप्तिरपि अस्ति। देहः देहस्यपि समाप्तिः अस्ति, यत्किमपि उत्पद्यते तस्यापि समाप्तिः अस्ति, अन्ततो गत्वा समग्र सृष्टेः अपि समाप्तिः अस्ति। एवं चेत् सर्वमपि यत्किमपि दृश्यकोटौ अस्माभिः दृष्टम्, अन्ततो गत्वा मनसः धर्माः, बुद्धेः धर्माः ते अपि, यथा भयं सदा सर्वदा भयमस्ति इति नास्ति, भयम् उत्पद्यते, नश्यते, पुनः उत्पद्यते, तथैव श्रद्धा अश्रद्धा यत्किमपि एतत् सर्वमपि उत्पद्यते, नश्यते, तिष्ठति, नाशं प्राप्नोति। एवं यथा एते सर्वेपि एतेषाम् उत्पत्तिः अस्ति, तथा एते ये उत्पद्यन्ते न तथा इयम् एषा चितिः उत्पद्यते, एतस्याः तथा उत्पत्तिः नास्ति, अतः नोदेति कदापि। एतदर्थमेव शास्त्रेषु उच्यते अजः, अर्थात अयमात्मा अजः, अजः इत्युक्ते न जायते, एतस्य आत्मनः जन्म नास्ति इत्यर्थः। नोदेति न च अस्तमेति, अयमात्मा तथा अस्तम अपि न गच्छति, यथा अन्ये सर्वे पदार्थाः तेषां समाप्तिः अस्ति। स्थूल देहस्य उत्पत्तिः स्थितिः नाशः तु अस्माकं कृते स्पष्टः अस्ति, परं सूक्ष्म देहस्य उत्पत्तिः स्थितिः नाशः एतस्मिन् स्थितिः इति स्पष्टमस्ति, उत्पत्तिः इति अस्पष्टमस्ति, नाशः इत्यपि अस्माकं कृते प्रश्नः अस्ति। अतः सूक्ष्मदेहः वारं वारम् अन्य देहं स्थूलदेहं प्राप्नोति, तदेव जन्म इति उच्यते। परम् एतस्य सूक्ष्मदेहस्य अपि नाशः अस्ति, एतस्य उत्पत्तिः अपि अविद्यया अस्ति, मायया अज्ञानेन अस्ति। अग्रे एतस्मिन् विषये आचार्यः वदिष्यति। अन्ततो गत्वा सूक्ष्मदेहस्य नाशः कदा सम्भवति? अज्ञानेन यस्य उत्पत्तिः भवति, ज्ञानेन एव तस्य नाशः सम्भवति। यस्मिन् विषये कारणम् अज्ञानमस्ति, तस्मिन् विषये अज्ञानस्य निवृत्तिः एव तस्य कारणं भविष्यति। अवबोद्धुम्। अतः एतस्य आत्मनः अज्ञानात् एव यदा देहमधिकृत्य मनः अधिकृत्य इन्द्रियाणि अधिकृत्य आत्मा इति पदप्रयोगः भवति, तदा देहम् इन्द्रियाणि एतत् सर्वं यदस्ति तद् अविद्यया अज्ञानेन अस्ति। अतः अज्ञानस्य नाशः तु ज्ञानेन एव सम्भवति। जगति एतत् सदा सर्वदा स्मरणीयम्। यदि बंधनं यदि वास्तविकम् अस्ति, तर्हि
वास्तविक कर्मणा एव बंधमुक्ति संभवति। बंधनम यदि अवास्तविकम अस्ति तर्हि अवास्तविक बंधनस्य मुक्तिः अवास्तविक कर्मणा भविष्यति। बंधनम यदि अज्ञानेन अस्ति तर्हि तस्य बंधनस्य तस्मात् बंधनात् मुक्तिः ज्ञानेन भविष्यति। उदाहरणम् एकं पश्यामः, स्पष्टं भविष्यति। कदाचित् कश्चन व्यापारी उष्ट्रं स्वीकृत्य, उष्ट्रे वस्तूनि स्वीकृत्य अन्य नगरं प्रति अर्थात ग्रामान्तरं नगरान्तरं गच्छति स्म। सायंकाले कुत्रचित् तेन स्थातव्यम्। मार्गे तम उष्ट्रं नेतुं नासिकायाः छिद्रे या रज्जुः एका भवति, बन्धिता भवति, सा रज्जुः भग्ना भवति। अपरा रज्जुः न आसीत्, कुत्रचित् आपणं गत्वा स्वीकरणीया आसीत्। अतः इदानीं सायंकालः अभवत्। प्रतिदिनम् उष्ट्रं सः बध्नाति स्म। बध्नातुं रज्जुः नासीत्, सा एव रज्जुः आवश्यकी भवति। तस्य नासिकायां या रज्जुः भवति सा रज्जुः तु भग्ना। अतः किं कृतवान् सः? प्रतिदिनमिव यथा मम हस्ते रज्जुः अस्ति इति एवं दर्शयति। अनन्तरम् उष्ट्रः न जानाति, न चिन्तयति रज्जुः भग्ना इति। अतः उष्ट्रः किं चिन्तयति? एषः इदानीं मां बध्नाति। अतः तस्य हस्तसंकेतमात्रेण उष्ट्रः उपविष्टः। सः अभिनयेन तत्र एवं बन्धनं करोति। प्रातः काले आगच्छति। अनन्तरम् उष्ट्रः तु किं चिन्तयति? अहं बद्धः अस्मि। परं स्वामी किं जानाति? रज्जुः नास्ति एव, बद्धः नास्ति इति जानाति। अतः स्वामी साक्षात् वदति उत्तिष्ठतु, ताडनं कर्तुं गच्छति। उष्ट्रः न उत्तिष्ठति। किमर्थम्? बन्धनं यदि वास्तविकम् अस्ति तर्हि उष्ट्रः कदा उत्तिष्ठति? वास्तविक बन्धनमोचनेन। तदा वास्तविक कर्मणा एव मुक्ति भवति। यदि कस्मिंश्चित् प्रकोष्ठे कश्चन कीलितः अस्ति तर्हि तत्र उपनिषत् श्रावयतु, प्रकोष्ठात् बहिरागमिष्यति। एतस्य प्रत्यक्षम् उदाहरणं यथा लभ्यते। कश्चन एकः उपनिषद् अध्ययनं करोति स्म। सर्वमपि एतत् सर्वं ब्रह्म सम्पूर्णं जगत् जगतिव किमपि नास्ति, ब्रह्मेव अस्ति, सर्वं चैतन्यम् अस्ति इति। कश्चन गजः उन्मत्तः अभवत्। सः उत्पातम् आरब्धवान्, धावनं कृत्वा आगच्छति स्म। सर्वे उक्तवन्तः मार्गे अयं ब्रह्मचारी, अरे अपसरतु अपसरतु। न सः मारयिष्यति, न कथं मारयिष्यति? सः अपि ब्रह्म, अहमपि ब्रह्म, ब्रह्म ब्रह्म कथं मारणं करोति परस्परम्? अनन्तरं शुण्ड्या गृहीत्वा उपरि दूरं क्षिप्तवान् सः गजः। अन्ततो गत्वा गुरुः वदति, अयि भोः, तदपि ब्रह्म, भवान् अपि ब्रह्म इति सत्यमस्ति, परन्तु सः यः मनुष्यः वदति स्म ततः मार्गतः गच्छतु, किं सः ब्रह्म नासीत्? तस्मिन् ब्रह्मणि भवतः विश्वासः अभवत्, एतस्मिन् ब्रह्मणि कथं विश्वासः न अभवत्? अयं ब्रह्म वदति इति गच्छतु। तात्पर्यं किमस्ति? यदि बन्धनं वास्तविकम् अस्ति तर्हि तस्य कृते वास्तविकं कर्म आवश्यकम् अस्ति। यदि बन्धनम् अवास्तविकम् अस्ति तर्हि तस्य कृते अवास्तविकं कर्म आवश्यकम्। सः उष्ट्रः बद्धः इति चिन्तयति, परन्तु तस्य बन्धनं वास्तविकं वा अवास्तविकं वा? अवास्तविकं। यतः रज्जुः नासीत्, अभिनयेनैव सः बद्धवान् आसीत्। अतः पुनः यदा सः आपणिकः उक्तवान्, अयि भोः, सायंकाले भवान्
अभिनयेन बन्धनं कृतवान् आसीत् खलु, इदानीं पुनः अभिनयेनैव मोचनं करोतु। अतः अभिनयं कृत्वा मोचनं करोति। अभिनयद्वारा बन्धनं वास्तविकं बन्धनं वा अवास्तविकं बन्धनम्? अवास्तविकमस्ति। बन्धनं यदि अवास्तविकमस्ति तर्हि अवास्तविककर्मणा पुनः अभिनयं कृत्वा मोचयति। यथा बन्धनं कृतवान् आसीत् तथैव इदानीं मोचनं करोति। उष्ट्रः उत्तिष्ठति, अहं मुक्तः इति विचिन्त्य। यदि बन्धनम् अज्ञानस्य अस्ति तर्हि तस्य कृते कर्म न आवश्यकम्। किम् आवश्यकम्? ज्ञानम् आवश्यकम्। अतः ज्ञानात् यथा रज्जुसर्पः, इदानीं तत्र यः सर्पः दृश्यते तस्य सर्पस्य कृते ज्ञानम् आवश्यकमस्ति। रज्जुरिति ज्ञाता चेत् सर्पः स्वयमेव अपगच्छति। अतः बन्धनं यादृशमस्ति तदर्थं तादृशः प्रयत्नः आवश्यकः भवति इति सामान्य सिद्धान्तः अस्ति। एवं एतस्यां सृष्ट्यां वयं यथा अहम् इति पदप्रयोगं कुर्मः तर्हि कं घटकम् अधिकृत्य पदप्रयोगं कुर्मः? तत् वास्तविकं वा अवास्तविकं वा सत्यं वा मिथ्या वा इति तस्य बोधः आवश्यकः अस्ति। तेनैव बोधेन अन्ततो गत्वा एषा या चितिः अस्ति एषा चितिः न तथा, अर्थात् एषा पुनः दृश्यं भवितुं नार्हति। यतः यत् किमपि उत्पद्यते तत्सर्वं नश्यते अपि। अयम् एषा चितिः अयं चेतनः न उत्पन्नः, अतः उत्पन्नः नास्ति। एतस्मात् कारणात् एतस्य अन्तः अपि नास्ति, अतः न अस्तम् एति। सदा सर्वदा तथैव न वृद्धिं याति। यदि उत्पद्यते तर्हि तस्मिन् षड्भावविकाराः भवन्ति। के षड्भावविकाराः? अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति। एते षड्भावविकाराः सन्ति। यदा उत्पद्यते तदा तस्मिन् एव एते सर्वे विकाराः भवन्ति। एषा चिति न उत्पद्यते नोदेति, तस्मात् एतस्याम् एते विकाराः न संभवन्ति। न अस्तमेति, न च वृद्धिं याति, न च क्षयं याति। पुनः यथा रूपं द्रष्टुं चक्षुः एतस्य आवश्यकता अस्ति। कश्चन प्रज्ञाचक्षुः अस्ति, सः तु वर्णं द्रष्टुं न शक्नोति, रूपं द्रष्टुं न शक्नोति। अतः रूपं द्रष्टुं चक्षुः आवश्यकमिति अनिवार्यम् अभवत्। एवं रूपं द्रष्टुं यथा चक्षुः इति एकं साधनमस्ति। अयं चितिः कस्य साधनस्य उपयोगं करोति? मनः द्रष्टुं चक्षुरिन्द्रियम् आनयति। चक्षुरिन्द्रिय द्वारा मनः द्रष्टुं शक्यते वा? बुद्धिं द्रष्टुं शक्यते वा? इत्युक्ते मनः बुद्धिः एतत् सर्वं यत् सुसूक्ष्ममपि अस्ति तत्सर्वमपि इयं चितिः एषा चितिः सर्वमपि पश्यति। एते सर्वे एतस्याः विषयाः भवन्ति। एतेषां बोधः इयं चितिः प्राप्नोति। अतः इयं चितिः एतेषां सर्वेषां बोधः प्राप्नोति इत्युक्ते एतान् सर्वान् प्रकाशयति। कथं प्रकाशयति इति काचित् प्रक्रिया अस्ति। तदग्रिमश्लोके वयं तस्मिन् विषये चिन्तयिष्यामः। इदानीम् आहत्य एतस्याः चितेः स्वरूपं किमस्ति? अयं चितिः स्वयं विभाति, अर्थात् एतस्याः ज्ञानस्य कृते
अन्यस्य कस्यापि घटकस्य आवश्यकता नास्ति। यथा चक्षुः, चक्षुषः ज्ञानस्य कृते मनः, मनः मनसः ज्ञानस्य कृते बुद्धिः, बुद्धिः बुद्धेः ज्ञानस्य कृते चैतन्यं, तथा चैतन्यं ज्ञातुम् अन्यत् किमपि इति नास्ति। अतः अयं चेतनः, इयम् एषा चितिः स्वयमेव विभाति। न केवलं स्वयं विभाति परन्तु अन्यान् अपि। इत्युक्ते संपूर्णं जगत् एतत् सर्वमपि एषा चितिरेव भासयति। एतस्य द्वारा एव प्रकाशः अस्ति। एकं सामान्यं लघु उदाहरणं भवन्तः स्वात्मानं स्वीकुर्वन्तु। जगति एतत् सर्वं दृश्यते, यत्किमपि पश्यति, यत् पश्यति तद् एतदस्ति इति वदति खलु। एतदस्ति इति तस्य सिद्धिः कथं भवति? यतः भवान् अस्ति तस्मात् भवान् तस्य सिद्धिं करोति। भवान् एकवारं नेत्रे निमील्य उपविशतु, अनन्तरं जगत् अस्ति। नेत्रे निमील्य उपविशति इत्युक्ते कश्चन मनुष्यः यदा मरणं प्राप्नोति तदा तस्य कृते जगत् अस्ति, संसारः अस्ति, कुत्र अस्ति? अर्थात् संसारस्य सिद्धिः अपि मद्द्वारा एव अस्ति, जगतः सिद्धिरपि मद्द्वारा एव अस्ति, मत्तः एव अस्ति। अहं यदि नास्मि तर्हि जगत् कुत्र भवति? जगत् कः दर्शयति, कः साधयति? न संभवति एव। अतः अहमेव समग्रस्य जगतः सर्वेषां विषयाणां प्रकाशकः अस्मि। मद्द्वारा एव प्रकाशते। मद्द्वारा एव प्रकाशते इत्युक्ते चैतन्यस्य प्रकाशः एव बुद्धौ अंतःकरणे भवति। चैतन्यमस्ति चेतेव अंतःकरणं कार्यं करोति। अंतःकरणे विद्यमानं चैतन्यम् एव अंतःकरणवृत्त्या सह मनरूपेण, बुद्धिरूपेण एवं अंतःकरणमेव तत्तद्रूपेण यदा भवति। अंतःकरणं तु स्वयं जडपदार्थः अस्ति, तस्मिन् सामर्थ्यं नास्ति, तद् न शक्नोति। तथापि अंतःकरणं तत् कार्यं करोति। किमर्थं? चैतन्यकारणात्, चैतन्येन सह इत्यस्मात् कारणात्। अतः तदेव अंतःकरणस्य सा एव वृत्तिः मनः वा। चक्षुरिन्द्रियस्य सर्वान् विषयान् चक्षुषमपि जानाति। चक्षुरिन्द्रियद्वारा यत् किमपि गृह्यते तदपि जानाति। यथा कैमरा द्वारा यत् किमपि गृह्यते तत्सर्वं वयं जानीमः खलु, तथैव चक्षुरिन्द्रिय द्वारा यत् किमपि गृह्यते तदपि सा एव चितिः जानाति। अतः एतत् सर्वम् अपि समग्रं विश्वं तस्य प्रकाशनं कः करोति? चैतन्यमेव। चैतन्यद्वारा एव। चैतन्यम् एकेन वाक्येन वदामः, चैतन्यम् अस्ति चेत् सर्वमस्ति, चैतन्यं नास्ति चेत् किमपि नास्ति। सामान्यम् उदाहरणं, मनुष्यः जीवति अस्ति चेत् सर्वं पश्यति, मनुष्यः नास्ति न जीवति चेत् किमपि द्रष्टुं न शक्नोति, तस्य पुरतः किमपि नास्ति। अतः एषा चितिः न उदेति, अर्थात् एतस्य आदिर्नास्ति, एतस्याः चितेः अन्तः अपि नास्ति। एषा चितिः न वृद्धिं याति न क्षयं याति, अर्थात् अव्ययम् अस्ति, अव्ययत्वेन। अतः अयमात्मा अव्ययः अजः इत्यादि शब्दैः उच्यते। स्वयं
विभाति अर्थात एषा चितिः स्वयमेव यथा सर्वान् विषयान् मनः इत्यादि सर्वान् विषयान् अपि प्रकाशयति पुनः स्वस्य प्रकाशस्य कृते अहमस्मि इत्यस्य कृते अन्यस्य साधनस्य आवश्यकता नास्ति। अहं पृच्छामि भवतः विषये, भवान् स्वयमेव पृच्छतु। प्रथमं भवान् अस्ति वा नास्ति इति पृच्छतु। अहं वदामि भवान् नास्ति, भवान् किं वदति? अहमस्मि। किमर्थम्? अहं वदामि भवान् नास्ति, 10 जनाः वदन्ति भवान् नास्ति चेत् किं? भवान् नास्ति इति भविष्यति। उपनिषद वदति भवान् नास्ति चेत् भवान् नास्ति इति भविष्यति। वेदाः वदन्ति भवान् नास्ति चेत् भवान् न भविष्यति इति अस्ति नैव। अर्थात् सहस्रं जनाः सर्वेपि प्रमाणानि सर्वेपि आगत्य सर्वमपि आगत्य वदन्ति भवान् नास्ति, तेन किं? भवान् नास्ति इति भवतः सिद्धिः भवति। अहमस्मि एव। अहमस्मि इत्यस्य कृते कोऽपि आगत्य वदति चेत् एव अहमस्मि इति नास्ति। अहमस्मि इत्युक्ते अहमस्मि एव। मम कृते कस्यापि प्रमाणस्य आवश्यकता नास्ति। महानन्दकारः अस्ति, किमपि न दृश्यते, तत्र भवान् अस्ति वा नास्ति? उपविष्टाः अन्ये सन्ति वा न सन्ति इति अवगन्तुं न शक्यते, परन्तु भवान् अस्ति वा नास्ति इति अवगन्तुं शक्यते वा न शक्यते? शक्यते, भवान् अस्ति। अतः स्वस्य कृते अन्यस्य कस्यापि द्रष्टुः आवश्यकता नास्ति, स्वयं विभाति। एषा चितिः स्वयं विभाति पुनः अन्यान् अपि प्रकाशयति। यतः जीवरूपेण देहरूपेण पश्यामः चेत् सर्वदेहेषु एषा चितिः एव अस्ति। मम देहे चितिः, भवतां देहे चितिः, भवन्तः अपि सर्वं पश्यन्ति अवगच्छन्ति, अहमपि सर्वं पश्यामि अवगच्छामि। मम कृते अर्थात् अन्यस्य साधनस्य आवश्यकता नास्ति, भवतः कृतेपि अन्यस्य साधनस्य आवश्यकता नास्ति। भवान् स्वात्मानं जानाति, अहमपि स्वात्मानं जानाति। भेदः कुत्र अस्ति? भवान् भवति अहमिति देहेषु भेदः अस्ति, सः भेदः एव वेदान्तं निराकरोति। अतः एकमेव चितिः इति अग्रे सः विषयः भविष्यति। आहत्य एकवारं श्लोकम् उच्चारयामः सर्वे मिलित्वा। नोदेति नास्तमेत्येषा न वृद्धिं याति न क्षयम् स्वयं विभात्यथान्यानि भासयेत् साधनं विना। नोदेति नास्तमेत्येषा न वृत्तिं याति न क्षयम् साधनं विना। इदानीम् इतः परमग्रे एषा चितिः अनन्तरम् अंतःकरणं। यतः अत्र द्रष्टा इति द्रष्टृत्वेन पूर्वं कानिचन पदानि आगतानि। यथा चक्षुः द्रष्टा इति पदम् आगतम्, तदनन्तरं मनः द्रष्टा इति पदम् आगतम्। एतेषु सर्वेषु द्रष्टृत्वं कथं प्राप्यते, किमर्थं प्राप्यते, किं कारणमस्ति, एतदपि सर्वं स्पष्टं भवेत्। एतदर्थम् अग्रे केचन श्लोकाः भविष्यन्ति। आहत्य प्रथमे श्लोके यदुक्तमासीत्, प्रथमं चक्षुः इति द्रष्टा
तर्हि चक्षुः कथं द्रष्टा नास्ति तस्य विवरणं कृतम्। मनः इति द्रष्टा, तर्हि मनः कथं द्रष्टा न भवति, मनः अपि विषयः अस्ति, तस्य विवरणं कृतं, तेषां धर्माः। अनन्तरं दृक् एव न तु दृश्यते, अर्थात दृक् दृक् एव, दृक् पुनः द्रष्टा दृश्यं न भवति, न दृश्यते, अर्थात दृक् न केनचित् दृश्यते, न कस्यचित् अन्यस्य दृष्टा भवति दृक् इति। अतः दृक् इति किम् अन्ततो गत्वा तदेव साक्षी, तदर्थमुक्तं चितिः एव दृष्टा अस्ति। अतः एषा चितिः किमर्थम् अन्यैः न दृश्यते, यतः अन्येषां पदार्थानां दर्शनाय अन्यस्य आवश्यकता भवति, परन्तु मम स्वात्मनः दर्शनाय अहमिति माम् अवबोद्धुम् अन्यस्य कस्यापि आवश्यकता न भवति। अहम् एव स्वप्रकाशः, अतः आत्मा स्वप्रकाशरूपः इति उच्यते। अयं स्वप्रकाशः आत्मा न केवलं स्वप्रकाशः, परन्तु एतस्मादात्मनः एव मनबुद्धिः इत्यादि आरभ्य सर्वमपि सम्पूर्णमपि जगत् अवबुध्यते, ज्ञायते एतस्मात् कारणात् एव। अतः दृक् एव न तु दृश्यते इति चतुर्थं चरणम् अत्र पंचमश्लोकद्वारा उक्तं, तस्य वर्णनं कृतं। किमर्थम् अयं दृक् एव, इयम् अयं द्रष्टा दृक् एव, इयं चितिः, एतत् चैतन्यम् एव सर्वेषां विषयाणाम् अथवा संपूर्णस्य जगतः अधिष्ठानमस्ति इति स्वरूपम् अग्रे वक्तव्यमस्ति, तत् वयम् अनन्तरं द्रक्ष्यामः। चिच्छायावेशतो बुद्धो पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। नमस्ते महोदय, मम एकः प्रश्नः। वदतु भगिनी। वदति दृगः दृग् इत्यस्य अपि च द्रष्टा इत्यस्य समानः अर्थः वा? दृक् दृक् इति एकं पदमेव, द्रष्टा इति तदपि पदं साध्यते। द्रष्टा इति यद्भवति तद् यथा द्रष्ट्रि इति मूलपदमस्ति, यथा कर्तृ भोक्तृ इति पदं भवति, तथा तद्वारा द्रष्टा प्रथमान्तो द्रष्टा कर्ता भोक्ता तद्वत् द्रष्टा इति भवति। दृक् इति साक्षात् यत् धातुः अस्ति, दृक् धातुः, तद् धातुः एव साक्षात् दृक् इति पदं प्राप्नोति, अतः दृक्। न, अहं तु पदानाम् अर्थविषयेन अत्र दृक् इत्युक्ते चैतन्यं, दृश्यः इत्युक्ते अनात्मा इति। ततः पूर्वं वयम् आत्मा अनात्मा इत्येतयोः एव विषये पठितवन्तः। इदानीं सत्यं। द्रष्टा इति नूतनम् आगतं, तृतीयं। तस्य समावेशः दृगेव वा? सः दृगेव द्रष्टा? द्रष्टा वा साक्षी अपि दृक् एव, द्रष्टा अपि दृक् एव। दृक् दृश्य धातुः अस्ति, दृक् दृश्य तस्मादेव दृक् पदस्यपि सिद्धि भवति, तस्य अर्थः द्रष्टा एव। दृक् इत्युक्ते द्रष्टा, तदेव पर्यायवाची एव अस्ति। अस्तु, धन्यवादः। द्रष्टा कः इति यदा वदामः तदा पश्यतु, दृश्यम् अधिकृत्य द्रष्टा इति निर्णयः भवति।
दृश्यम अधिकृत्य यथा अहम पश्यामि इति दृश्यमस्ति, दृश्यम अधिकृत्य एतस्य दृश्यस्य अहम द्रष्टा। तथैव कार्यमधिकृत्य कर्म अधिकृत्य एतस्य कर्मणः अहम कर्ता। भोगमधिकृत्य एतस्य भोगस्य पदार्थस्य अहम भोक्ता। तथैव मननम अधिकृत्य अर्थात मनसः विषयम अधिकृत्य अहम मंता। बुद्धेः विषयम अधिकृत्य विज्ञानम अधिकृत्य अहम विज्ञाता। तो दृष्टि, श्रोत्री, मंत्री, विज्ञात्री एते सर्वेपि पदप्रयोगाः तत्तत् विषयानुसारेण भवति। मननम अधिकृत्य मंत्री, दृश्यम अधिकृत्य दृष्टि, विज्ञानम अधिकृत्य विज्ञात्री, भोगम अधिकृत्य भोक्त्री एवं प्रयोगः। परंतु आहत्य अंततो गत्वा दृष्टा, भोक्ता, मंता, विज्ञाता सः कः इति साचितिः एव, चैतन्यमेव। अर्थात चैतन्यमेव यदा दृष्टिवृत्ति रूपेण अंतःकरणस्य वृत्त्या सह दृष्टिवृत्ति रूपेण यदा चैतन्यं परिचिनोति तदा दृष्टा इति उच्यते। तदेव चैतन्य तस्यैव चैतन्यस्य परिचयः यदा श्रोतृवृत्ति रूपेण भवति तदा श्रोता इति उच्यते। आहत्य चैतन्यस्य उपरि एतत् सर्वम् आरोपणमेव अस्ति, अध्यारोपः एव अस्ति। परं चैतन्यमेव तत्र द्रष्टारूपेण, भोक्तारूपेण, मंतारूपेण। अतः द्रष्टा अपि दृश्य विषयस्य ज्ञाता, मंता अपि मननात्मक विषयस्य ज्ञाता। चिति एव ज्ञात्री चिति एवमेव सर्वेषां विषयाणाम् आहत्य एते विषयाः तत्तद् विषयम् अधिकृत्य एवम् उच्यन्ते। तात्पर्यं किं? साक्षी वदामः वा, द्रष्टा वदामः वा, दृक् वदामः वा, समान एव अर्थः अस्ति। तत्र कर्तृत्वमपि नियोज्यते वा? कर्तृत्वम् अस्ति, कर्ता तदर्थं तदेव तर्हि यथा श्रोता इति एतत् सर्वं निवेशितं तद्वत् कर्ता इति अपि निवेशितं वा तत्र? सत्यं, दृष्टा तदपि आरोपितमेव। तदपि आरोपितमेव अस्ति। अन्यथा आत्मा तु स्वयं अकर्ता अभोक्ता इति उच्यते खलु। तथापि कर्ता अहम् इति वदामः खलु। अतः कर्ता अहं वदामः तर्हि देहेन्द्रियाणि अधिकृत्य एव अहं कर्ता इति भवामि। अतः देहेन्द्रियाणां यत्किमपि एतेषां धर्माः कार्यं चलनं, गमनं, आगमनं सर्वं देहस्य कार्यं, मननं सर्वं इन्द्रियाणां कार्यं, मनसः कार्यं, दर्शनम्, अवलोकनं, श्रवणं, एतत् सर्वम् इन्द्रियाणां कार्यम्। अतः देहः यथा गच्छति आगच्छति, आत्मा कुत्र गमिष्यति? चैतन्यं तु सर्वत्र तथा सर्वत्र व्याप्तमस्ति। चैतन्यः लेफ्ट टू राइट 1 सेंटीमीटर अपि कर्तुं न शक्नोति। कंप्लीटली पैक् अस्ति, कंपैक्ट तथा इतस्ततः भवितुं न शक्नोति। कुत्र गमिष्यति? यदि चैतन्यम् इतः तत्र गच्छति तर्हि चैतन्यं विहाय अन्यत् किमपि इति सिद्धं भवति। अतः अद्वयं न भवति, अद्वयम् एकम् इति सिद्धं न भवति। अतः गमनागमनं सर्वं चैतन्ये नास्ति एव, गमनागमनं सर्वम् उपाधौ अस्ति। अतः उपाधिम् अतिकृत्य एव गमनागमनस्य आरोपणं भवति। तथैव कर्मणः आरोपणं भवति। कर्म करोति इति कर्ता इति उच्यते। भगवद्गीतायां कर्ता इत्यस्य महती व्याख्या अस्ति। न महोदय, मम प्रश्नः अस्ति, इदानीम् इन्द्रियाणि यत् पश्यन्ति तत् मनसा गृह्यते, मनसा यत् क्रियते तत् बुद्ध्या गृह्यते, बुद्ध्या यत् क्रियते तत् चैतन्येन गृह्यते इति उक्तम्। इदानीम् एतावता तत्र चैतन्यस्य ग्राहकः इति धर्मः आरोपितः भवति किल? एवमेव चितेः
कर्तृत्वमपि क्षम्यतां द्रष्टृत्वमिति द्रष्टा इति अपि आरोपितं, परन्तु तत् पश्यति एव, जानाति एव चैतन्यं सर्वं, तर्हि कथम् आरोपः इति भवति? तदेव इतः परं तत् कथम् आरोपः इति भवति तदेव उच्यते। इतः परं किं वदिष्यन्ति आचार्याः? एकं चैतन्यं, द्वितीयम् अंतःकरणम्, अंतःकरणस्य धर्माः, अतः अहंकृति अहंकारः इति सर्वम् अग्रे उच्यते। तत् कथं प्राप्यते? अतः अंतःकरणस्य अंतःकरणमधिकृत्य एव चैतन्ये कर्तृत्वम् आरोपितं भवति। एतत् विवरणमेव अग्रे अस्ति, एतत् सर्वम् उच्यते तत्र। आहत्य चैतन्यम् इत्युक्ते चैतन्यस्य इत्युक्ते निर्गुण निराकार रूपं यत् वयं वदामः निर्गुण शब्देन, निर्गुण निराकार रूपेण वदामः इत्युक्ते निर्गुणत्वं, निराकारत्वं, अरूपत्वम्, अर्थात् रूपमपि नास्ति, गुणाः न सन्ति, आकारः नास्ति, स्वयं अकर्ता अभोक्ता किमपि नास्ति। परन्तु तदेव चैतन्यं यदा माया सहितं भवति तदा सगुण साकार परमेश्वरः इति उच्यते। तथैव माया सहितमेव सर्वसृष्टेः निर्माणम् अस्ति, मायायाः एव कार्यमस्ति। अतः सृष्टौ अपि ये देहाः सन्ति तदपि मायायाः एव कार्यमस्ति। अत्र किमस्ति? अहं स्वात्मनः स्वरूपं विस्मृत्य अनात्मभिः सह अनात्मनां धर्मम् अधिकृत्य अहमिति पदप्रयोगं करोमि। अतः तदेव अस्ति अज्ञानं। तस्य ज्ञानस्यैव निवृत्तिः तु आवश्यकी भवति, तदर्थमेव प्रकरणमस्ति। अस्तु, तर्हि चितेः द्रष्टा इति आनेतुं तत्र माया सहितत्वम् आवश्यकं। तर्हि अवश्यं, यतः द्रष्टृत्वं चेत् अंतःकरणमेव चेत् प्रमाता किमस्ति? प्रमाता अस्ति चेतेव, प्रमाता एव यदा दृश्यं पश्यति तदा द्रष्टा उच्यते। प्रमाता एव यदा कार्यं करोति तदा कर्ता उच्यते। प्रमाता एव विविध रूपेण उच्यते। अतः प्रमाता इत्युक्ते अंतःकरणं चैतन्यम्, अंतःकरणं च चैतन्यं च द्वयोः यदा उपरोक्त कथित संबंधः प्राप्यते, अर्थात न वास्तविक संबंधः, कथित तदेव चिदाभासः अथवा प्रतिबिंबः इत्यादि, प्रतिबिंबवादः, चिदाभासवादः इत्यादि रूपेण जनाः वदन्ति, आचार्याः वदन्ति। अतः तदेव तस्य कृते कारणं भवति अंतःकरणम्। अतः अंतःकरणमधिकृत्य एव, उदाहरणं यथा यदि अस्माकं ग्लास उपनेत्रम्, इदानीम् उपनेत्रस्य यः वर्णः अस्ति काचस्य, काचस्य वर्णानुसारमेव पुरतः विद्यमानानां पदार्थानां दर्शनं भवति खलु। अतः कदाचित् श्वेतमपि रक्तं दृश्यते, कृष्णमपि कृष्णमस्ति, परन्तु कृष्णेन सह किञ्चित् विचित्रवर्णः अपि भवति। अतः यथा तथैव चक्षुः यथा अस्ति, चक्षुः यदि सम्यक् कार्यं करोति स्पष्टं दृश्यते। चक्षुः यदि चक्षुषि रोगाः सन्ति, यथा शल्यचिकित्सानन्तरं सम्यक् द्रष्टुं शक्यते इति पश्यामः खलु। तर्हि समस्या कुत्र अस्ति? चक्षुषि। परन्तु चक्षुकारणात् एव अहमन्धः इति प्रयोगः भवति। अतः आत्मनि न तु अन्धत्वम् अस्ति, परन्तु अन्धः इति उच्यते, तस्मात् कारणात् एव। अतः एतत् सर्वं प्रमाता, अंतःकरणमेव प्रमाता उच्यते,
ततः एव प्रमाण प्रमेय व्यवहारः प्रचलति। प्रमाण प्रमेय व्यवहारान्तर्गतमेव द्रष्टृत्वं कर्तृत्वं मन्त्रत्वं सर्वमपि अस्ति। सर्वं तत्रैव तस्मिन्नेव अस्ति। एतदेव कारणम्। अस्तु, धन्यवादः। अस्तु, अन्यत् किमपि? धन्यवादः महोदय। ओम तर्हि स्वामीजी धन्यवादः। धन्यवादः स्वामी। स्वामीजी ओम धन्यवादः महोदय। ओम धन्यवादः। मिलामः पुनः।